अस्तु मान्यः मङ्गलाचरणं कुर्मः। ॐ विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रं पन्न आसुव वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हरतिवन्तोऽष्टुय्यमानोऽप्यगुणो विभुर्विजयतेतराम् पूर्वार्धे कथितास्तु पञ्चमाध्यायवर्धिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकात्यायनपतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः मान्यः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्य अस्माकं क्रमे एकषष्टः पाठः अथवा एकषष्टितमः पाठः प्रवृत्तः। अस्मिन् पाठे तत्र सर्वादौ वयं सूत्रं यत् पठितवन्तः तत् सूत्रं दुहः कब्घश्च इति। तत्र सुबन्ते उपपदे दुह प्रपूरणे इति धातोः कप् इति प्रत्ययः भवति, अपि च दुह धातोः यः हकारः तस्य स्थाने घकारादेशः भवति इति सूत्रस्य अर्थः दृष्टः। कामं दुग्धे, कामम् अर्थात् अभीप्सितं दुग्धे इति अर्थे कामदुघा इति रूपम् अस्माभिः साधितं। ततः परम् अन्येभ्योऽपि दृश्यन्ते इति सूत्रं पठितं। छन्दसि इति यत् अनुवृत्त्या अत्र अष्टाध्याय्यां प्रचलति पदं तस्य निवृत्तिः अत्र जाता भवति। किञ्च इतः पूर्वं विद्यमानेभ्यः सूत्रेभ्यः तत्र मनिन् क्वनिप् वनिप् विच् इति एते प्रत्ययाः धातोः भवन्ति इति तत्र दृष्टं। किञ्च तत्र शृधातोः मनिन् इति प्रत्ययं कृत्वा अस्माभिः तत्र शर्मा सुशर्मा इति रूपं साधितं। किञ्च प्रातर इति उपपदेन गतौ इति धातुः क्वनिप् इति प्रत्ययं कृत्वा तत्र प्रातरित्वा इति उदाहरणं साधितं। प्रकृते तत्र उभय प्रयोगद्वये अपि तत्र सुशर्मा इति प्रयोगे तत्र आर्धधातुकस्य इड्वलादेः इत्यनेन मन् इति मनिन् प्रत्ययस्य यः इडागमः प्राप्तः भवति तस्य निषेधः नेड् बशिकृति इति सूत्रेण कृतः। अतः तत्र सुशरिमन् इति अनिष्टः प्रयोगः न जातः, सुशर्मा इति अपेक्षितः प्रयोग एव अस्माभिः प्राप्तः। सुशर्मा एवमेव तत्र प्रातरित्वा इति च उदाहरणान्तरम् अस्माभिः साधितं। प्रकृते तदेव क्वनिप् प्रत्ययस्य वन् इति शेषे प्रातरित्वन् इति शेषः अत्रापि नेड् वशीकृत इत्यनेन प्राप्तस्य इडागमस्य निषेधः कृतः। एतत् उदाहरणं साधितम्। एतावान् विषयः अस्माभिः गते पाठे पठितः आसीत्। एषः एकषष्टितमः पाठः अस्माकं क्रमे प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे तत्र अग्रिमः पाठः आरब्धः भवति। द्वाषष्टः पाठः अथवा द्वाषष्टितमः पाठः अस्माकं क्रमे आरब्धः भवति। मन्ये गतं पाठं पुरस्कृत्य भवतां स्पष्टता स्यात्, चिन्तनं च भवद्भिः कृतं स्यात्। कोऽपि प्रश्नः यदि स्यात् भवन्तः पृच्छन्त्येव। अतः इदानीम् अग्रिमं सूत्रं वयं पठामः। अग्रिमं सूत्रमस्ति विड्वनोरनुनासिकः स्यात् इति सूत्रस्य पदच्छेदः अस्माभिः द्रष्टव्यः। तत्र अ, विड्वनोः
इति सप्तमी विभक्तेः द्विवचनान्तम् इदं पदं भवति। अनुनासिकस्य इति षष्ठी विभक्तेः एकवचनान्तं भवति। आत् इति विधीयमानं प्रथमान्तं पदं भवति। अ, एषः षष्ठाध्यायस्य प्रसङ्गः वर्तते। तत्रापि चतुर्थः पादः एकचत्वारिंशम् इदं सूत्रं भवति। अङ्गाधिकारे इदं सूत्रं भवति। अङ्गस्य इति अधिकारे एतत् सूत्रम् अन्तर्भूतं भवति। तत्र आम्, शेषपूरणेन सूत्रार्थः उच्यमानः वर्तते ग्रन्थकारेण। नाम अनुनासिकस्य आत् स्यात् इति कथयति। नाम अनुनासिकवर्णः यः वर्तते तस्य अनुनासिकवर्णस्य स्थाने आत् आत् इत्यत्र तपरकरणम् अस्ति। दीर्घः आकारः एव विवक्षितः। अणुदित्सवर्णस्य च प्रत्ययः इत्यनेन अस्य एष आकारः अस्य सवर्णस्य ह्रस्वस्य अकारस्य प्लुतस्य वा अकारस्य ग्रहणं न कुर्यात्। तदर्थं तपरकरणस्य फलं तपरस्तत्कालस्य इति भवति इति वयं जानीम एव। अतः तत्र दीर्घः आकारः एव अनुनासिकस्य स्थाने भवति। परन्तु परनिमित्तम् अत्र वर्तते विट् इति प्रत्ययः। वन् इति वा इति च प्रत्ययः। विट् च वन् च विड्वनौ तयोः विड्वनोः इत्येवं रीत्या इतरेतरयोगद्वन्द्वसमासः प्रकृते क्रियते इति सूत्रार्थः। विट् पक्षे उदाहरणं द्रक्ष्यामः। ततः परं तत्र वन् प्रत्ययपक्षे अपि उदाहरणं वयं द्रक्ष्यामः। तत्र प्रथमम् उदाहरणं तावत् विजायते इति विजावा। विजावा इति उदाहरणम् अस्माभिः द्रष्टव्यं वर्तते। विशेषेण जायते इति विजायते। नाम विशेषप्रकारेण यस्य विशिष्टा काचित् उत्पत्तिः भवति सन्ततेः, पुत्रस्य, पुत्राणां, अपत्यस्य अथवा यस्य कस्यापि पदार्थस्य, सः विजावा इति भवति। तर्हि विउपसर्गपूर्वकः यः जन् धातुः वर्तते तस्मात् अन्येभ्यो विदृश्यन्ते इति एतेन सूत्रेण वनिप् प्रत्ययः भवति। मनिनः उदाहरणम् अस्माभिः दृष्टं सुशर्मा। क्वनिपः उदाहरणम् अस्माभिः दृष्टं प्रातरित्वा। क्रमशः तर्हि अन्येभ्यो दृश्यन्ते इत्यत्र ये प्रत्ययाः उक्ताः तेषु प्रत्ययेषु तत्र क्रमशः उदाहरणानि अग्रे उपस्थापयन् अस्ति। अतः तत्र वनिपः इदम् उदाहरणं भवति विजावा। विटः विषये पश्चात् चर्चां कुर्मः यथा विड्वनोः इत्युक्तम्। अतः प्रकृते वि उपसर्गपूर्वकः यः जन् धातुः तस्मात् अन्येभ्यो दृश्यन्ते तेन वनिप्। वनिपः वन् अवशिष्यते पकारस्य इतसंज्ञा भवति। इकारः उच्चारणार्थकः भवति। विजन् जनी प्रादुर्भावे इति धातुः भवति खलु। अतः विजन् वन् विउपसर्गपूर्वकः जन् धातुः। जनी इति ईदित् भवति धातुः। अपि च वनिपः वन् अवशिष्टः। अतः विजन् वन् इति अवस्थायाम् आर्धधातुकस्य इडबलादेः इत्यनेन प्राप्तस्य इडागमस्य तत्र विड्वनोरनुनासिकः स्यात् इत्यनेन सूत्रेण निषेधः क्रियते। अतः क्षन्तव्यः, नेडवशीकृति इति सूत्रेण निषेधः क्रियते। अतः विजन् वन् इत्येव स्थितिः तत्र तिष्ठति। ततः अनन्तरं जनधातोः अन्ते नकारः अनुनासिकः वर्तते। ततः परं वन् इति प्रत्ययः अर्थात् वनिपः तत्र यः वन् इति अवशेषः अस्ति सः प्रत्ययः अपि परतः दृश्यमानः वर्तते। अतः तत्र वन् इति प्रत्यये परतः जन् धातोः यः नकारः तस्य स्थाने आकारादेशः क्रियते। वि जान् नै न तथा न वि जन वि ज आ वन् वि ज आ इति स्थिते ततः
अकस्सवर्णदीर्घः इत्यनेन सवर्णदीर्घे सति विजावन् इति शब्दः सिद्धः भवति। ततः स्वादिषु प्रत्ययेषु परतः यथा राजन् इति शब्दात् राजा राजानौ राजानः इत्यादीनि रूपाणि साध्यन्ते, तद्वत् अस्य विजावन् इति शब्दस्यापि विभक्तिकार्यं कृत्वा विजावा विजावानौ विजावानः विजावानं विजावानौ विजावनः इत्यादीनि रूपाणि भवन्ति इति एषः कश्चन अत्र विशेषः वर्तते। महोदय, आ, तत्र अन्येभ्यो दृश्यन्ते इति सूत्रेण तत्र केचन धातवः किमपि न उक्तं किल? तत्र वनिप् इति उक्तं। वनिप् अपि च वन् प्रत्ययद्वयोः समानः प्रत्ययो वा? नैव वनिपः वन् इति अवशिष्यते खलु। ओ एवं वा? अस्तु। वस्तु तर्हि वनिपः अपि वन् एव अवशिष्यते। अतः यः कोऽपि तादृशः प्रत्ययः यस्य वन् इति शेषः, तस्य हम्म। ग्रहणमत्र विड्वनोः इति इत्यादि सूत्रे वन् इत्यनेन करणीयम्। अस्तु, परन्तु अन्येभ्यो दृश्यन्ते इति सूत्रं सर्वेषां धातूनां कृते भवति वा आमां, तथा? नाम इतः पूर्वम् अष्टाध्याय्याम् अस्तु। वेदे ये धातवः परिगणिताः, हम्म। तान् धातून् विहाय अन्येऽपि केचन धातवः लक्ष्यानुरोधेन सन्ति, येभ्यः एते मनिन्नादयः प्रत्ययाः दृश्यन्ते। ओ ते के एवं। अथवा ते के प्रयोगाः भवितुमर्हन्ति इति ग्रन्थकर्त्रा सङ्कलय्य उपस्थापिताः सन्ति मान्यः। ओ एवं वा? अस्तु अस्तु महोदय। इदानीं वनिप् प्रत्ययान्तस्य अन्यत् एकम् उदाहरणं पश्यामः, अवावा इति। तत्र ओणति अथवा तत्र अपसारणं करोति अथवा अपनयनं करोति। ओण्ऋ अपनयने हृदित् अस्ति धातुः। ओण्ऋ अपनयने आम्। तर्हि तत्र ओण् धातुः तस्य ओ इति ओण् इति अवशिष्यते। ऋकारस्य उपदेशजनुनासिक इत्यनेन इतसंज्ञा भवति। ओण् इति अवशिष्यते। अनेभ्योऽपि दृश्यन्ते इति सूत्रेण वनिप्रत्ययः भवति मान्यः। ततः ओण् वन् इति जायते। ओण् वन् इति स्थिते प्राप्तस्य इडागमस्य निषेधः भवति। तदनन्तरं विड्वनोरनुनासिकस्यात् इत्यनेन सूत्रेण ओण् इत्यत्र विद्यमानस्य णकारस्य आकारादेशः भवति। ओ आ वन् इति स्थिते एचोयवायावः इत्यनेन ओकारस्य स्थाने अवादेशः जायते। अव आ वन् मेलनेन अवावन् इति शब्दः मूलतः सिद्धः भवति। ततः राजन् एतस्य यथा राजा, तद्वत् अवावन् एतस्य अवावा इति रूपं विभक्तिकार्यं कृत्वा भवति। अवावा अवावानौ अवावानः, नाम यः कोऽपि अपनयनं करोति कस्यचिदपि विषयस्य वा पदार्थस्य वा, सः अपनयनस्य कर्ता अवावा भवति इति भावः। समीचीनम्। आं महोदय। अत्र विटः उदाहरणं न दत्तवान् एषः। क्षणमेकम् काशिकां पश्यामः। विड्डुबनोरनुनासिकस्यात् विटिवनि च अब्जा गोजा ऋतजा अद्रजाः ऋग्वेदस्य उदाहरणानि एव दत्तानि सन्ति। जन सन खन क्रम गमो विट् इति विट् प्रत्ययः। जन सन खन क्रम ग्रमो विट् ऋतजा एतदस्ति पश्यन्तु। ऋत इति उपपदे सति जनधातोः विट् प्रत्ययः सर्वलोपी अस्ति। अतः ऋतजन् इति शब्दः भवति।
अनेन तत्र विट् प्रत्ययः भवति। तर्हि ऋतजन्, विटः सर्वलोपः, ऋतजन् इति शब्दः भवति। राजन् इत्यस्य यथा राजा तद्वत् ऋतजन् इत्यस्य ऋतजा। प्रायः विडन्तानि उदाहरणानि वैदिकानि, अत एव एतेन वयं पठितवन्तः न महोदय, विट् प्रत्ययः जनसन खन खम खनो विट् इति सूत्रं पूर्वं पठितवन्तः किल? आ, नास्ति वा? नास्ति नास्ति, तत्र अधो नन्नेति तत्र त्यक्त्वा आगतम्। अस्तु अस्तु। हम्म, मध्ये तत्र विट् प्रत्ययस्य सूत्रद्वयमेव पठितं, क्रव्ये च अधो नन्ने इति एव तत्र। न एतत् सूत्रं पूर्वं जनसनखनक्रमौगमो विट्। एकक्षणम् एकक्षणम्। अष्टाध्यायीमस्ति, परन्तु सिद्धान्तकौमुद्यस्य क्रमे नास्ति महोदय। एकक्षणम् एकक्षणम्। जनसनखनक्रमगमो विट्। हा, प्रायः वैदिके प्रकरणे उपन्यस्तं वा इति भाति। एकक्षणमत्र पश्यन्तु। 2982। 2982। न न, एतत् विडुवनूलनु नास्ति। न न न, अहं तु अन्यदेव पश्यन् अस्मि। हा, तदस्ति खलु, किं जनसनखन। न, सम्यगेव पश्यन् अस्मि, परन्तु जनसनखन इति विषये भवत्या जिज्ञासा कृता। थ्री फोर् परसूत्रमस्ति। वन् थ्री हा, हा, एतत्तु अग्रे अस्ति, वैदिकप्रक्रियायामस्ति, एतावता न। आम् आम्, न पठितवान्। तत् त्यक्त्वा तत्र विट् प्रत्ययेषु अधो नन्ने क्रव्ये च इति सूत्रद्वयं पठितम् अस्माभिः। हा, तदेव तदेव, सम्यक् सम्यक्। तदेव, एतद् वैदिकप्रक्रियायाम् आगमिष्यति। अस्तु। अत एव अत्रापि उदाहरणानि न दत्तवान्। विट् प्रत्ययान्तस्य प्रकृते किमपि उदाहरणं न दत्तवान्। यद्यपि मुख्याधारा तु अत्र आम् आम्, चतुर्णां सत्य। प्रत्ययानामेव प्रवर्तते। अतः अग्रे दत्तं प्रायः महोदय, अत्र नास्ति इति मत्वा न हम्म, पाठितं किल? तदेव तदेव। आचार्य, आम्, मन्यः। इदानीं भवान् काशिकावृत्तिं दृष्टवान् खलु? आमाम्। तत्र ऋग्वेदं पुरस्कृत्य उदाहरणं दत्तवान्, आमाम्। परन्तु अन्येभ्यो अपि दृश्यन्ते इति सूत्रे हम्म, छन्दसि इति निवृत्तम् इति दत्तं खलु? आम्। किमर्थं ऋग्वेदेन तत् उदाहरणं दत्तवान्? छन्दसि इति निवृत्तम् इति तु तृतीयाध्यायस्य प्रसङ्गः। अस्मिन् सूत्रे दत्तं खलु, आ, अन्येभ्योऽपि अत्र दृश्यन्ते दत्त तत्र छन्दसि इति निवृत्तम्। अत्र न दत्तं। विड्वनो इत्यत्र ऋग्वेदस्य उदाहरणानि दत्तानि। एकक्षणं पश्यन्तु। विड्वनोरनुनासिकः स्यात् इत्यत्र काशिकायां वेदस्य उदाहरणानि दत्तानि। विड्वनो इति तु षष्ठाध्यायस्य प्रसङ्गः मन्यः। एतत्तु आनुषङ्गिकरूपेण अथवा सन्दर्भानुरूपेण सन्दर्भानुसारं मध्ये नाम अस्य सूत्रस्य कृदन्तेन सह सम्बन्धः अस्ति, अतः मध्ये इदं सूत्रं पठितम् अत्र ग्रन्थकारेण। वस्तुतः तु विट् प्रत्ययान्तानि उदाहरणानि ऋग्वेदे भवन्ति। वन् प्रत्ययान्तानि उदाहरणानि तु अत्र सन्ति, पश्यन्तु। अग्रे जावा, विजावा, वन् विजावा, अग्रे जावा। अन्येभ्यः दृश्यन्ते इति वनिपु। ह, अपि च ऋतजा, ह, नृषा, ऋतज, कूपखा शतक इत्यादि अन्यानि उदाहरणानि तत्र तु विट् प्रत्ययस्य वर्तन्ते। अपि च सर्वाणि अत्रापि ऋग्वेदस्य न सन्ति, अन्यानि अपि सन्ति। कूपखाः, एतत् खन् धातोः उदाहरणम् अस्ति। सहस्रखाः, दधिक्राः, क्रमधातोः दधिक्राः, गमधातोः अग्रे गाः, इमानि उदाहरणानि सन्ति। तत्र विट् प्रत्ययस्य कानिचन ऋग्वेदे अपि सन्ति, कानिचन लोके अपि दृश्यमानानि सन्ति इति अस्ति काशिकायाम्। अतः
विड्बनोरनुनासिकः स्यात् इति आत् विधानं षष्ठाध्याये अस्ति। तत्र छन्दसि इति निवृत्तं वा सम्बद्धं वा इति चर्चायाः अपेक्षा नास्ति। तस्याः चर्चायाः अपेक्षा अथवा सम्बन्धः कुत्र अस्ति? तत्र तृतीयाध्याये, यत्र वयम् अन्येभ्यो विदृश्यन्ते इत्यनेन प्रत्ययान् पठन्तः स्मः। अत्र पश्यतु। अस्तु अस्तु। हा, अत्र पश्यतु। विजुपे छन्द आतो मनिन् कोनि मनि पश्चा इत्यादि इत्यादि। अत्र छन्दसि एतस्य छन्दसि सः इत्यस्मात् अनुवृत्तेः अनुस्यूतता वर्तते, परन्तु न न समीपे एव अस्ति खलु। विजुपे छन्दसि विच् उपे छन्दसि विच् अतः तत् छन्दसि एतत् सूत्रद्वये एव, अत्र न इति तत्रत्यः सः विषयः। सम्यक् मान्यः? आम् आम् आम्। अस्तु, इदानीम् अग्रे पश्यामः। तर्हि अन्येभ्यः दृश्यन्ते इत्यत्र चर्चितं यत् प्रत्ययचतुष्टयं, तेषु अन्तिमः विच् इति। तद्विषये तत्सम्बद्धानि उदाहरणानि अपि उपस्थापयति, कथयति। विच्, रोट्, रेट् इति। तत्र आम्, रोट् रेट् इति उदाहरणद्वयम् अस्ति। सुगण इत्यपि अस्ति। पश्यामः, आदौ रोट् इति साधयामः। अत्र रुष धातुः, रिष च धातुः। रोट् इत्यत्र रुष, रेट् इत्यत्र रिष इति धातुः भवति। धातुद्वयात् अन्येभ्यो दृश्यन्ते इत्यनेन विच् प्रत्ययः भवति। विचः सर्वलोपः भवति। चकारः इति संज्ञकः, इकारः उच्चारणार्थः, वकारस्य वेरपृक्तस्य लोपः इत्यनेन लोपः भवति। तत्र रुष रिष प्रायः हिंसार्थकम् अस्ति धातुद्वयमपि इति अहं चिन्तयामि। तथापि ऋष्तु हिंसात्मकम् अस्ति, हिंसायाम् इति अस्ति महोदय तत्। हिंसायां रिष अपि प्रायः खलु। रिष तदपि हिंसायामेव अस्ति, हिंसा। तदपि खलु। आम् आम् महोदय, सत्यम्। अस्तु, तर्हि हिंसार्थकं नाम यः हिंसां करोति सः रोट् भवति अथवा रेट् भवति। आम्, तर्हि रुष विच्, विचः सर्वलोपः, उभयत्रापि सर्वलोपः। तदनन्तरं काचित् प्रक्रिया समाना एव वर्तते। उभयत्रापि पुगन्तलघुपदस्य चैतन्येन गुणः भवति। रुष् इत्यत्र ओकारः गुणः भवति, रिष् इत्यत्र एकारः इति गुणः भवति। तथा सुबुत्पत्तिः भवति। सुपः हल्ङ्याभ्यो दीर्घात् सुतिस्फुर्तुं हल् इत्यनेन लोपः भवति। जलाञ्जषोऽन्ते इत्यनेन जष्ट्वेन षकारस्य डकारः भवति। रोड् रेड् इति जायते, ततः चर्त्वं भवति विकल्पेन वावसाने इत्यनेन। अतः रोट् रेट् इत्यपि प्रयोगाः भवन्ति। तर्हि तत्र रोट् रोषौ रोषः, यथा त्विष शब्दस्य रूपाणि भवन्ति खलु। त्विड् त्विषौ त्विषः, तद्वद् एतेषामपि रूपाणि भविष्यन्ति हलन्त पुल्लिङ्गरूपेण। षकारान्त हलन्त पुल्लिङ्ग परतया रूपाणि भविष्यन्ति। एवमेव यः सम्यक्तया गणनां करोति, कौण्टिङ्ग् करोति, सः सुगण इति भवति। सन्धिप्रकरणे सुगणीशः इति प्रयोगः साध्यते खलु। तर्हि तत्र सुगण आम् इति आम्। हङ्गमो ह्रस्वादजिगमनो नित्यम् इत्यत्र। तत्र सुगण इति कथं सिद्ध्यति इति चेत् गणसङ्ख्याने इति धातुः भवति। एषः अदन्तः भवति मान्यः, चुरादिषु पठितः भवति, अकारान्तः धातुः। अतः सुगण सत्यापपाशरूपवीणातुलश्लोकसेनालोमत्वचवर्मवर्णचूर्णचूरादिभ्यः इत्यनेन स्वार्थेणिच् प्रत्ययः भवति। सुगण सु उपपदे सति सुगण णिच्, णिचः इ अवशिष्यते। अतो लोपः इत्यनेन णकारोत्तरवर्तिनः अकारस्य लोपः भवति, सुगणि। ततः अन्येभ्यो दृश्यन्ते इत्यनेन विच् भवति, तस्य सर्वलोपः भवति, सुगणि। एकक्षणम् एकक्षणं, विद्युत् गता अस्ति, अन्तर्जालमेव
अन्तर्जालं योजयामि इति तथा अस्ति। ग्रहण भो ग्रहण। अन्यः श्रूयते महोदय, मध्ये स्थगितम्। मध्ये विद्युत् गता अतः दूरवाणीतः अन्तर्जालं योजितवान्। अस्तु, अन्यः पुनः दर्शयामि फलकम्। आम्, तर्हि सुगणि, ततः विचः तु सर्वलोपः क्रियते एव। तदनन्तरं प्रकृते णेर्णिटि इति अस्ति खलु, अनिडादौ आर्धधातुके परतः णेर्लोपः भवति, अतः णिच् यः अस्ति तस्य लोपः भवति, अतः सुगण इत्येव अवशिष्यते। सुगण, सुगणौ, सुगणः इत्यादीनि रूपाणि अस्य भवन्ति इति अस्ति अत्र विशेषः। तर्हि एतावान् विषयः स्पष्टः खलु मान्यः? महोदय, स्पष्टः अस्ति। सम्यक्। अग्रिमं सूत्रं पश्यामः। अग्रे सूत्रं भवति क्विप् च इति। सूत्रे द्वे पदे स्तः। क्विप् प्रथमविभक्तेः एकवचनं, च इति अव्ययपदं भवति। तत्र धातोः प्रत्ययः परश्चैते अधिकाराः सम्बध्यन्ते, किञ्च अन्येभ्योऽपि दृश्यन्ते इति सूत्रात् दृश्यते इति एकवचनेन परिणामम् अथवा परिवर्तनं प्राप्य अत्र अनुवृत्त्या आगच्छति। सूत्रार्थः क्रियते अयमपि दृश्यते, नाम धातुभ्यः क्विप् इति प्रत्ययः अपि दृश्यते इति। अयमपि सर्वलोपी भवति। पकारस्य इति संज्ञा इकारः उच्चारणार्थः वेरपृक्तस्य वकारस्य। कथयति तत्र सत्सु द्विष इति त्वस्यैव प्रपञ्चः। पूर्वम् अस्माभिः एकं सूत्रं पठितं, भवन्तः स्मरेयुः। सत्सु द्विषद्रुह दुह युज विद विदच्छिदजिनी राजामुपसर्गेऽपि क्विपु इति। तेनापि क्विप् विहितः। परिषत्, उपनिषत् इत्यादीनि रूपाणि तत्र साधितानि आसन्, भवन्तः स्मरेयुः। कथयति इति, नाम सत्सु दुष इति क्विद्विधायकं सूत्रं तु इति अवधारणार्थे भवति। अस्यैव प्रपञ्चः, नाम क्विप् च इति सूत्रस्य एव प्रपञ्चः भवति इति। प्रपञ्चः नाम विस्तारः, ततः स्पष्टतार्थं तत् कथितम्। क्विप् च इति उक्तं चेत् सत्सु द्विषद्रुह इति सूत्रस्य वस्तुतः अपेक्षा एव नास्ति इति। महोदय, परन्तु तस्मिन् सूत्रे तत्तु पूर्वं सूत्रम् एकषष्टितमं सूत्रमस्ति तत्तु। अस्तु, तर्हि तत्र क्विप् च इत्यनेन तत्र कस्य च इत्यनेन कस्य किं वदामि, तत्र ग्रहणं ग्रहणमस्ति तत्र। क्विपः एव ग्रहणं, नाम अन्येभ्यो दृश्यन्ते इत्यनेन किम् उक्तम् इत्यनेन वणिप् हा, नाम एतेन, नाम लोके अन्येपि केचन प्रत्ययाः सन्ति, अन्येपि केचन धातवः सन्ति ये तत्र विधीयन्ते। तेभ्यः एते विधीयन्ते के, विच्, क्विप् विधीयते मनिन् वा? इत्यादयः। तर्हि तत्र उच्यते, तर्हि अन्ये नाम धातुभ्यः क्विप् अपि दृश्यते इति। अन्येभ्यः इति एवम्। नानुवर्तते, दृश्यन्ते इति अनुवर्तते एकवचनतया। नाम धातुभ्यः क्विप् अपि अनुवर्तते कर्तृर्थे। तर्हि तत्र पूर्वसूत्रस्य अपेक्षा एव नास्ति किल?
न, पूर्वसूत्रेण तु क्विप् न विधीयते खलु। पूर्वसूत्रेण तु मनिन् विच् मनिन् क्वनिप् मनिप् एते चत्वारः विधीयन्ते न अन्ये। न एतत् सूत्रं नास्ति सत्सु द्विषुतुः हा हा, तत्। सत्यं, तस्य तस्य सत्यं। पूर्वं यत् सत्सु दुषदृह इति पठितम् अस्माभिः, अत्र हम्म, एकषष्टितमं सूत्रं, नाम सत्यं। तत् सूत्रम् अस्य एव प्रपञ्चः वर्तते। यतः तत्र क्विप् इति उक्तः, पश्चात् अनुक्षणम् णुनि प्रत्ययस्य प्रसङ्गः आरब्धः। सत्यं पुनः सत्यं। अत्र आगत्य क्विप् स्मृतः। तर्हि हम्म, अत्र उच्यते वस्तुतः सत्सु द्विषद्रुः इति सूत्रं क्विप् च एतस्यैव प्रपञ्चः, नाम विस्तारः वा अथवा स्पष्टतार्थम् उक्तं तावदेव। यदि तत् सूत्रं नास्ति तदापि कार्यं चलति इति अन्ततः भावः। एवं वा, अस्तु अस्तु। तथा अस्ति अत्र। प्रायः नाम भ्रमं प्राप्नुवन्ति ये किञ्चित् व्याकरणक्षेत्रे प्रविष्टवन्तः एव भवन्ति आरम्भस्तरे। क्विप् च इत्यनेन क्विप् वा अथवा सत्सु दुष इत्यनेन वा उभयथापि शक्यते खलु इति चेत् तर्हि तत्र कौमुदी आगत्य मार्गदर्शनं करोति। अस्तु, सम्यक्, तदपि सूत्रं रचितं सूत्रकारेण, परन्तु तन्नास्ति चेदपि क्विप् च इत्यनेन निर्वाहः भवितुमर्हति, नास्ति क्लेशः इति। सम्यक् मान्यः। आं तर्हि महोदय। अस्य उदाहरणं पश्यामः। उखासृत् इति अस्ति उदाहरणम्। उखासृत् इति। तर्हि अत्र कथं विग्रहः इति चेत् उखायाः स्रंसते, स्रंसु धातुः अस्ति अवस्रंसनार्थे। अवस्रंसनं नाम पतनं। तर्हि तत्र उखा ङस् इति पञ्चम्यन्तात्, पञ्चम्यन्ते उपपदे स्रंसु उदित धातुः उकारस्य इति संज्ञा भवति। स्रंस् इति अवशिष्यते। स्रंस् इति धातोः क्विप् च इत्यनेन क्विप् इति प्रत्ययः भवति, तस्य सर्वलोपः। तर्हि प्रकृते अ, उखा इत्युक्ते किम् अस्ति उखा महोदय? इति कश्चन पात्रविशेषः भवति मन्यः। तत्रापि अ, नाम यथा अ, स्थाल्याकारः। वस्तुतः अमरकोशे तु अस्य पर्यायशब्दः साक्षात् स्थाली इति दृश्यते। अस्माकमत्र उत्तरे हाण्डी इत्यपि वदन्ति। वृन्दावनादिषु गच्छन्ति तत्र तु हाण्डी शब्दः प्रसिद्धः भवति। अस्तु, उखा नाम स्थाली भवति। स्थालीं तु वयं जानीमः एव, स्थालिका, स्थाली। तद् बहूनां धातूनां भवितुमर्हति। रजतस्य, सुवर्णस्य, स्टील्, अथवा पाषाणस्यापि भवति। ततः स्रंसते, ततः पतति, यत् तत् उखासृत् भवति मान्यः। इदानीं यथा स्थाल्याम् आहारः स्थापितः अस्ति, अ, तर्हि भक्षणसमये किमपि स्थालितः बहिः आगत्य यत् पतति, अथवा स्थाल्यां पाकः क्रियमाणः अस्ति, तर्हि पाकसमये स्थालितः बहिः किमपि पतति, तत् यत् पतति तत् उखास्रत् भवति इति। सम्यक् मान्यः। तर्हि उखास्रंस् इति स्थिते क्विप् कृतः, क्विपः सर्वलोपः। स्रंस् नाम स्रंस् इति धातौ यः अनुनासिकः अस्ति, अनुस्वारः, अनुस्वारादपि पूर्वं सः नकारः भवति, तस्य अनिदितां हल उपधायाः क्ङिति अन्यत्र इदं सूत्रं पठितं भवति, तेन तस्य लोपः भवति, उखास्रस् इति जायते। ततः सुबुत्पत्तिः, सुपः हल्ङ्यादिना लोपः भवति। ततः षड्लिङ्गप्रकरणे एकं सूत्रं पठितं भवति, वसुस्रंसु ध्वंस्वनुडुहान्दः। तेन सूत्रेण तत्र सकारस्य स्थाने दकारादेशः भवति। उखास्रद्
इति जायते। ततः वावसाने इत्यनेन विकल्पेन चर्तुं भवति। उखास्रत् उखास्रद् इति रूपद्वयं सिद्धं भवति मान्यः। स्पष्टम्? आम् आम् महोदय। आम्। एवमेव अग्रिमः प्रयोगः वर्तते पर्णध्वत् इति। पर्णात् ध्वंसते। ध्वंसु धातुः अपि अवस्रंसनार्थे एव भवति। अवस्रंसनं नाम पतनम्। तत्र आम्, पर्ण इति पञ्चम्यन्ते उपपदे ध्वंस धातोः क्विप् च इत्यनेन क्विप् भवति। अन्या सर्वापि प्रक्रिया उखास्रत् इति वदेव भवति। अनिदितां हलोपधायाः ङिति इत्यनेन अनुनासिकस्य लोपः भवति। पर्णध्वस् पुनः तदेव सूत्रं। वंसु स्रंसु ध्वंसनुहान्तः इत्यनेन सकारस्य दकारः। ततः विकल्पेन चर्तुं कृत्वा तत्र पर्णध्वत् पर्णध्वद् इति रूपद्वयं लब्धं भवति मान्यः। महोदय, तत्र अनिदितां हल् उपधायाः इति कथं प्रवर्तते? क्विप् इति अस्ति वा? अस्तु, क्विप्। ओ, इति। अनिदितां हल उपधायाः कुङिति कित्वा ङित्वा परतः अपेक्षितः भवति। तदर्थम् अत्र क्विप् यः सर्वलोपी अस्ति सः कित् अस्ति एव, अत एव तस्य कित् करणम्। अस्तु, हल् अत्र तु हल् इति दलस्य प्रयोजनं, ध्वंस इति धातोः तः। अस्तु। हम्म, पर्णयोगः ध्वंसयोगः क्विप् इति भवति, तस्मात् हम्म। हलन्तं धातु अस्ति। हलन्तः यः धातुः तस्य आ, उपधाभूतः यः अनुनासिकः, परन्तु सः हाँ। धातुः इदितपि न भवेत्। तत् परतः तस्य अनुनासिकस्य लोपः भवति, नकारस्य लोपः भवति। नकारस्य अनुस्वारस्य लोपः भवति, अतः तत्र पर्णध्वंस्। ओके, आम्, आम्। ध्वस् भवति। सकारस्य स्थाने पुनः किं भवति? वसुस्रंसु ध्वंसनुडुहान्तः इत्यनेन दकारादेशः यथा उखास्रत् इत्यत्र कृतः तद्वदेव। स्रंस् इति, स्रंस् इति अस्ति तस्मिन् स्रंसु अस्तु। अस्ति तत्र। ओ, एवम्। अस्तु अस्तु। एवमस्ति मान्यः। अग्रिमः प्रयोगः अत्र भवति वाहभ्रट् इति। वाहात् भ्रंशते। भ्रंशु अवस्रंसने अयमपि धातुः अवस्रंसनार्थकः एव भवति। वाहयति इति वाहः नाम यः कोऽपि उत्थाप्य नयति। वाहनं वा अश्वः वा वृषभः वा महिषो वा यः कोऽपि। तस्मात् यः पतति भ्रंशते सः वाहभ्रट् भवति। तर्हि वाह इति पञ्चम्यन्ते उपपदे भ्रंशु अवस्रंसने इति धातुः। अयमपि उदित् भ्रंश। वाह भ्रंश भ्रंश धातुः क्विप् प्रत्ययः क्विप् चैत्यनेन सर्वलोपः। अनिदिताम् इत्यादि सूत्रद्वारा न लोपः। वाह भ्रश इति जायते। ततश्च सुबुत्पत्तिः तस्य सुपः अल्ङ्यादिना लोपः। व्रश्च भ्रश्च सृजमृजयजभ्राज छशांशः यतः भ्रंश धातु शकारान्तः इत्यनेन सूत्रेण तत्र शकारस्य स्थाने मूर्धन्य शकारादेशः जायते। वाह भ्रश तथा जष्ट्वेन डकारः। वाह भ्रड् विकल्पेन चर्त्वेन तकारः अपि भवति। वाह भ्रट् वाह भ्रड् इति रूपद्वयम् अत्र लभ्यते मान्यः। वाह ब्रेड् अपि च वाह ब्रेड् अपि भवति वा आम्, रूपद्वयम्? आम्, आम्। लिह सत्यम्। शब्दवत् यथा हाँ। तद् लिड्। लिड् लिट् लिड् लिड्। हाँ, लिड् लिड्। अस्तु लिट् लिड् अस्तु। उभयथा अपि भवति तत्र। सत्यम्। एवम्। अस्तु अस्तु। तर्हि अग्रिमं सूत्रं पठामः। अग्रिमकक्षायां पठामः वा महोदय? अस्तु तर्हि मान्यः। अद्य तर्हि एतावदेव भवतु। भवन्तः अत्र चिन्तनं। सूत्रद्वयं पर्याप्तं प्रायः अस्तु सम्यक् सम्यक्। तर्हि मङ्गलाचरणं कुर्मः यदि विषयः सर्वोऽपि स्पष्टः अस्ति। ॐ विश्वानि देव सवितर्दुरितानि परासु वा यद्भद्रं तन्न आसु वा वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हरदिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयते तराम्
पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकाध्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नम ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। एवञ्च वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृदन्तप्रकरणस्यास्य अस्माकं क्रमे एषः द्वाषष्टितमः पाठः सम्पन्नतां गतः। अग्रिमम् अग्रिमे पाठे अग्रिमं विषयम् अग्रिमं सूत्रमादाय उपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः शुभदिनं। नमो नमः। धन्यवादः महोदय।